कवच। एकस्मिन्नेव काले तो पार्वती प्राह शङ्करं लम्बोदरमुखं दृष्ट्वा शनैश्चरं विडम्बतं। यदि पुत्रे तव स्नेहो वर्तते प्राणवल्लभ कवचं ब्रूहि देवेश दुष्टग्रह निवारणम्। श्रीशिव उवाच कवचं शृणु देवेश लोकानां हितकारकं राहुकेतुश्च भौमश्च तथा सूर्यसुतादयः सर्वे प्रशमनं जान्ते ये जाने ग्रहपीडका अशिकसमयात् पाठात् सर्वपीडा समाकुला नश्यन्ते ज्वलिते वह्नौ सल्लभा इव सर्वदा। शिरो मे भास्कर पातो कण्ठं पातो निशाकरा हृदयं मङ्गलं पातो नाभि मे पातु चन्द्रजः। गुरुदक्षकरं पातो वामहस्तं च भार्गवा गुह्यं शनैश्चर पातो राहुकेतुश्च पादको। रक्षाहीनानि चाङ्गानि ग्रहाः सर्वे निरन्तरं पान्तु देवा सदा कालं शरीराणि च सर्वतः। इदं तु परमं दिव्य गुह्यागुह्यतमं परं य पठेते प्रयतो भक्त्या त्रिसन्ध्यं श्रद्धयानितः। वशीभूता ग्रहा तस्मै सत्यं सत्यं महेश्वरे। इति श्री युधजयार्णवे पार्वती ईश्वर संवादे नवग्रह कवचं सम्पूर्णम्। रवि महाग्रह स्तोत्रम्। ॐ अस्य श्री रवि महाग्रह स्तोत्रस्य काश्यप ऋषिः अनुष्टुप् छन्द श्री रवि महाग्रह देवता रवि महाग्रहस्य प्रीतये विनियोगः। अथ ध्यानम्। जवाकुसुम सङ्कासं काश्यपेयं महाद्युते धुन्तारे सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। सप्ताश्वो वाहन सूर्यो वरदः पद्मलाञ्छना सर्वतेजोमयो देवः स्मातर्व्योऽर्कग्रहः सदा। आदित्य भास्करं चण्डं चण्डरश्मि द्विजाकुलं ग्रहाणामधिपं सूर्यं मार्तण्डं सर्वशोषणं भर्तारं सर्वलोकानां प्रभवं च दिवाकरं सुरसुतं दिवानाथं तमसंघातकं शुचे प्रभाकरं कश्यपेयं सप्ताश्वरथवाहनं हन्तारं सर्वसत्त्वानां छायाहृदयवल्लभं दुर्निरीक्ष्यं दुराधर्षं दुःखदारिद्र्यनाशनं ग्रहाणामग्रराणनं मिहिरं प्रणमाम्यहं। 25 नामानि रवे यत्नेन जपठेत् स चिरायु भवेत् नित्यं पुत्रवान् जायते ध्रुवं। प्रज्ञा लक्ष्मीर्यशः कीर्ते धनधर्मा विवर्धनं दुष्टग्रह प्रशमनं शस्तशुभविनाशनं। रवे स्तोत्रं विदं पुण्यं प्रातरुत्थाय जपठेत् शत्रूणां मर्दनं तस्य तेजसूर्यसमं भवेत्। यत्फलं गोसहस्रस्य कोटियज्ञेषु यत्फलं यत्फलं लभते मर्त्यो रविस्तोत्रस्य कीर्तनात्। आदित्यस्य नमस्कारं यः कुर्वति दिने दिने जन्मान्तर सहस्रेषु दारिद्र्यं नोपजायते। श्लोकोदयं समोच्चार्यम् उदये जो रविं नमे सर्वसिद्धि भवेत् तस्य। किं पुनः स्तोत्रपाठके। इति श्री स्कन्धपुराणोक्त रविमहाग्रहस्तोत्रं सम्पूर्णम्। ॐ चन्द्रमहाग्रहस्य स्तोत्रम्। अस्य श्री चन्द्रमहाग्रहस्तोत्रस्य आत्रेय ऋषे अनुष्टुप् श्रीचन्द्रमहाग्रहदेवता चन्द्रमहाग्रहस्य प्रीतये विनियोगः। ध्यान देव्य शङ्खं तुषाराभं क्षीरोदानवसम्भवं नमामि शशिनं भगत्या शम्भोर्मुकुटभूषणं स्फटिकाद्रिसमं प्रेक्ष्यं यमुनादेशसम्भवं दशशोभानं वन्दे गोत्रमात्रेयसम्भवं क्षीराब्धितनयो देवो निशानाथो जगद्गुरुः औषधीनामधिपति ह्रीमरश्मि महेपते क्षीराब्धितनया भ्राता शोभापूर्ण जगत्त्रयः जटाजूटो जटावासो प्रभा सम्पूर्णमण्डल द्विजराजु अङ्कयुक्तश्च ऋषिनाथ क्षमामते पतेः रोहिणी वल्लभचन्द्रे देवानां सुखदायकः 25 नामानि सदा ज प्रातः पठे तस्य चन्द्रस्य सततं प्रीतिर्भवति निश्चला प्रीतिश्चन्द्रमसोजस्य ग्रहास्तस्य शुभङ्करः विपरीतो विदोजस्य ग्रहाः सर्वे तथा विधा। चन्द्रस्तोत्रमिदं पुण्यं श्राद्धकाले जः पठेत् पितर तस्य तुष्यन्ति विश्वो दिव्यै सह चिरं क्षयो वृद्धि यथा कृष्णे शुक्ले चन्द्रस्य जायते तथा शत्रुक्षयं जाति आत्मवृद्धिश्च जायते। मनुष्याणां यथा राजा देवानां पुत्रः तथा तथा सर्वग्रहे चन्द्रः श्रेष्ठो सर्वबलाधिकः सर्वग्रहबले हीने शुभदाता शशि भवे बलस्था निर्बला सर्वे हीने चन्द्रमसो बले इति ज्ञात्वा नरो नित्यं शुचिस्तगतो मानसः। चन्द्रस्तोत्रमिदं पुण्यं पठेत् सन्ध्यासमन्वितः जस्तु स्तोत्रमिदं पुण्यं सोमवारे नरः पठेत् स लभे सर्वकामाश्च शम्भोर्वचनमब्रवीत्। इति श्री स्कन्धपुराणोक्त चन्द्रमहाग्रहस्तोत्रं सम्पूर्णम्।